पुराहयग्रीवमहासुरेण षष्ठान्धरान्द्योद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृदेषु वेदेष्वधिल्सकिलमत्स्यरूपं सत्यव्रतस्य द्रमिळादिभर्तुर्नदीजले तर्पयदस्तदानीम् कराञ्जलौ सञ्जलिदाकृदिस्त्वम् अदृश्यधा कश्चन बालमीन क्षिप्तं जले त्वां विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिक्कलशीं च कूपं वापीं सरश्चानशिषे विभो योगप्रभावाद् नीतस्तदस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदि दृक्षुमेनं सप्ताहमास्वेदि वदन्नयासि प्राप्ते त्वदुक्ते हनिवारि परिप्लुदे भूमितले मुनीन्द्र सप्तर्षिभिः शरणं ययौ त्वां धरां त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुः स्तदादे तत्कम्बकम्ब्रेषु जतेषु भूय स्तमम्बुदोराविरभूर्महीयान् चषा कृतिं योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिम्बन्धु आकृष्टनौ मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो त्रिवरेण तेन ज्ञानं परं चोपदिशन्नचारी कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्ताप्य सत्यव्रतभूमिपन्तम् वैव मनुमादधान क्रोधाध्यग्रीवमभिद्रुदो भू स्वतुङ्गृङ्गक्षदवक्षसन्तं दैत्यं, निगमान् गृहीत्वा विरिञ्जये प्रीतकृदे ददान प्रभञ्जनागारपदे प्रभाया सर्वत्र गोविन्दनामसङ्कीर्तनम् ഗോവിന്ദ ഗോവി ഗോവിന്ദഖില ഗുരു ഭഗവന്നമസ്തേ ഹരേ ശരണം ശരണം